सर्वेभ्यः नमो नमः। श्रृङ्खलायाः अन्तिमभागे पुनः स्वागतम्। संक्षिप्तसारांशः। प्रथमभागे चित्रपद्धत्याः उत्पत्ति, रचनाकारस्य माहात्म्यं च वर्णितः। द्वितीयभागे त्रयाणां श्लोकानां भावान्, तेषां शब्दचित्रकृतीः च वर्णितः। तृतीयभागे अन्येकस्य श्लोकस्य भावं, तत् शब्दचित्रकृतिः च वर्णितः। अधुना अस्मिन् भागे अधिकाभिचारान् आनन्दयामः। यथा पूर्व उक्तम्, इयं श्लोकः अपि अनुष्टुप् छन्दे रचितः। चित्रपद्धतेः श्लोकः पापाद पापाद पापा पादपाद दपादपा दपादपा पादपाद पाद पाद दपादपा। पाठकानां हिताय श्लोकस्य अर्थः आङ्ग्लभाषायाम् अधः दत्तः। श्लोकस्य शब्दचित्रं चतुर्दलपद्मबन्धनम्। विकल्पकेन चतुर्दलपद्मस्य सुन्दरं चित्रमपि दत्तम्। चित्रात् सम्पूर्णश्लोकं पठितुं शक्यते। प्रयासं कर्तुम् इच्छति वा? अस्मिन् अद्वितीयश्लोके केवलं 2 अक्षरौ स्तः। विकल्पकेन अक्षरद्वयेन 11 निमिषेषु रचितं श्लोकम् अस्माकं कल्पनातः परं भवति खलु। प्रत्येकपदस्य अक्षरविभागः अधः सारणीषु दर्शितः। सारणीयां श्लोकपठनस्य भिन्नमार्गाः अपि दर्शिताः। समरेखपङ्क्तयः 2 मार्गौ यथा दर्शितम्। पठनस्य अन्यमार्गः लम्बरेखस्तम्भाः अधः उपरि च 2 मार्गौ यथा दर्शितम्। पठनस्य अन्यमार्गः लम्बरेखस्तम्भाः उपरि अधः च 2 मार्गौ यथा दर्शितम्। पठनस्य अन्यमार्गः प्रदक्षिणसमरेखपङ्क्तयः 2 मार्गौ यथा दर्शितम्। पठनस्य अन्यमार्गः अप्रदक्षिणसमरेखपङ्क्तयः 2 मार्गौ यथा दर्शितम्। पठनस्य अन्यमार्गः प्रदक्षिणलम्बरेखस्तम्भाः 2 मार्गौ यथा दर्शितम्। पठनस्य अन्यमार्गः अप्रदक्षिणलम्बरेखस्तम्भाः 2 मार्गौ यथा दर्शितम्। एतत् पूर्वत्रयं च अङ्गीयदृश्यान् द्रष्टुं सर्वेभ्यः धन्यवादाः। एते अङ्गीयदृश्यान् चित्रपद्धतीं श्रीमान् वेदान्तदेशिकां च महान्तौ उद्वर्णयिताः इति अहं मन्ये। एतानि काव्यस्य संक्षिप्तानि एव। रचनाकाराय श्रद्धाञ्जलिरूपेण
पूर्णकाव्यं पठित्वा अग्रिमपीढीम् उत्तरयामः। भवान् पूर्वम् अङ्गीयदृश्यान् त्यक्तवान् चेत् यूट्यूब् मध्ये @श्रीधर्K7006 इत्यस्य सदस्यतां द्रष्टुं शक्नोति। श्रीरामपादुकयोः आशीर्वादाय शुभाशयाः। धन्यवादाः। सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावतीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्ति।